वाच्मि सत्यं वच्मि अवाध्वम् अवावक्तारम् अवाश्रोतारम् अवादातारम् अवाधातारम् अवानुचानमवशिष्यम् अवापश्चात्तत् अवापुरस्तत् अवोत्तरतत् अवादक्षिणात्तत् अवाचूर्ध्वात्तत् अवाध्वरात्तत् सर्वतो मम पाहि पहि समन्तत् त्वं मन्मयास्त्वं चिन्मयः त्वम् आनन्दमयास्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तास्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरपो नलो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कलात्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रास्त्वं इन्द्रास्त्वं अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वरा परातराः अर्धेन्दुलासितं तरेण रुद्धम् एतान्नवामनुस्वरूपं गाकरा पूर्वारूपम् आकरो मध्यमरूपम् अनुस्वराश्चन्त्यारूपम् बिन्दुरुत्तरारूपम् नदा सन्धनं सन्धिता सन्धिः सैषा गणेश विद्या गानकऋषिः निश्चित् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः।